सज्जनौ रामसोमौ। एषः रामः, एतस्य सहोदरः सोमः। एतौ सर्वदा सहैव भवतः। प्रतिदिनं प्रातः सहैव विद्यालयं गच्छतः। तत्र पाठं सहैव पठतः। सायं सहैव विद्यालयतः प्रत्यागच्छतः। एकदा तौ मार्गे एकं धनस्यूतं प्राप्नुतः। तम् आरक्षकालयं नयतः। तयोः व्यवहारेण आरक्षकाधिकारी सन्तुष्टः। एतौ सज्जनौ स्तः, परधनं न इच्छतः। अतः एतयोः कृते पारितोषिकं ददामि इति वदति। किन्तु तौ पारितोषिकं मास्तु इति वदतः गृहं प्रत्यागच्छतः। जननी जनकः च तयोः प्रशंसां कुरुतः। कथा अवगता वा? प्रश्नः। रामस्य सहोदरः कः? रामस्य सहोदरः कः? तौ प्रातः किं कुरुतः? तौ प्रातः किं कुरुतः? तौ धनस्यूतं कुत्र नयतः? तौ धनस्यूतं कुत्र नयतः? तौ किं न इच्छतः? तौ किं न इच्छतः?